सङ्कटनाशनगणेशस्तोत्रम् नमो नमस्ते नमो नमस्ते किलकारकाय सर्वेन्द्रियाणामधिवासिनेऽपि नमो नमो भूतमयायते स्तु नमो नमो भूतकृते सुरेश नमो नमः सर्वधियां प्रबोद नमो नमो विश्वलयोद्भवाय नमो नमो विश्ववृथे किलेश नमो नमः कारन नमो नमो वेदविदामदृश्य नमो नमः सर्वपरप्रदाय नमो नमो वागविचारभूत नमो नमो विघ्ननिवारणाय नमो नमो भक्तमनोरथग्ने नमो नमो भक्तमनोरथज्ञ नमो नमो भक्तमनोरथेश नमो नमो विश्वविधानदक्ष नमो नमो दैत्यविनाशहेतो नमो नमः सङ्कटनाशकाय नमो नमः कारुणीकोत्तमाय नमो नमो ज्ञानमयायतेस्तु। स्तु नमो नमो ज्ञानविनाशनाय नमो नमो भक्तविभूतिदाय नमो नमो भक्तविभूतिहन्त्रे नमो नमो भक्तविमोचनाय नमो नमो भक्त नमो नमस्ते प्रविभक्तमूर्ते नमो नमस्तत्त्वविबोधकाय नमो नमस्तत्त्वविदुत्तमाय नमो नमस्ते किल कर्मसाक्षिणे नमो नमस्ते गुणनायकाय इति श्रीगणेशपुराणे उपासनाखण्डे चत्वारिंशोऽध्याये देवकृत सङ्कटनाशनगणेशस्तोत्रम् सम्पूर्णम्